जय कृष्ण आज निमित्त पंधरावा गीतेचा पंधरावा अध्याय पठन करूयात योगेशं सच्चितानंद वासुदेवजप्रिय धर्मसंस्थापक वीर कृष्ण वंदे जगद्गुरू कृष्ण वंदे जगद्गुरू कृष्णं वन्दे जगद्गुरु ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमध्शाखम् अश्वत्थं प्राहुरव्ययं छन्दांशि यस्य पर्णानि यस्तं वेद सवेदवित् अधोश्च ऊर्ध्वं प्रसुतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नन्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमूलं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिप्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वै द्वैर्मुक्तास्सुखदुःखसैज्ञैर्गच्छन्त मूढाः पदमव्ययन्तत् न तत् भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यद्वाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि त्वैतानि संयाति वायुर्गन्धाणि श्रोत्रं चक्षुस्पर्शणं च रसनं घ्राणमेव च अधिष्ठायमनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैन पश्यन्त्यत्मन् व्यवस्थितं यतन्त्यप्यकृतात्मानो नैनं पश्यन्ति चेतसः यदिगत तेजो जगद्दासयतेखि य्रमशी यच्चानो तत्जो विदिमा गाश्य भूता धारायामोजसा पुष्णा चौषधी सर्वा सोमो भूत्वा रसात्मकः अहम् वैश्वानों भूवा प्राणीना प्राणापानसमायुक्तः पचाम्यन्यञ्चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहणञ्च वेदेश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च अक्षर सर्वाणि भूता कूटस्थो अक्षर उच्यते उत्तम पुरुषस्तन्य परमात्मेुदारुत यो लोकत्रयमाविश्य बिभर्त विवेश्वर यस्माक्षरमती तो हम अक्षरादपि चोत्तम अतस्मी यो मूढ़ो जानाति पुरुषोत्तमं स सर्वविज भजति माम सर्वभावेन भारत इति गुह्यतमं शास्त्रं इदं मुक्तमय नगम एतत्बुध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ओम तसदिति श्रीमद्भगवद्गीता उपनिषत्सु ब्रह्मविद्यायam योग्यशास्त्रे श्रीकृष्णा अर्जुनसंवादे पुरुषोत्तम नाम पंचदशोध्याय श्रीकृष्णापणमस्तु हर नम हरे नम हरे नम